जय शनिदेव भक्तों। प्यारे भक्तों, क्या आप भी अपनी गरीबी से बहुत ज्यादा परेशान हैं? आप दिन रात ही सोचते रहते हैं कि हमारी गरीबी कैसे दूर हो। यही चिंता आपको दिन रात सताए रहते हैं कि कैसे पैसों का प्रबंध किया जाए कि हमारा भी जीवन खुशहाल हो जाए, हमारे भी जीवन से गरीबी हमेशा के लिए खत्म हो जाए। आप बहुत ज्यादा मेहनत और प्रयास करते हैं, फिर भी आपकी गरीबी खत्म नहीं हो रही। तो प्यारे भक्तों, आप चिंता बिल्कुल भी ना करें। अगर आज आपको भगवान शनिदेव का यह वीडियो प्राप्त हो गया है तो आप सारी चिंताओं को छोड़कर एकदम खुश हो जाएंगे, क्योंकि भक्तों, शनिदेव महाराज अपने भक्तों की पुकार बहुत ही जल्द सुन लेते हैं और जिस भक्त के ऊपर शनिदेव की कृपा हो जाती है उसे जीवन में कभी भी पैसों की कमी नहीं होती, उसके जीवन में धन दौलत की कभी कमी नहीं होती। प्यारे भक्तों, आपको बता दें कि जिस व्यक्ति के ऊपर शनिदेव महाराज की कुदृष्टि हो जाती है उसका जीवन तो नरक के समान हो जाता है। उसका जीवन, प्यारे भक्तों, आपको बता दें कि उसका जीवन दुख संकटों से भर जाता है। उसके जीवन में हमेशा ही परेशानी बनी रहती है। परंतु भक्तों, आपको घबराने की बिल्कुल भी आवश्यकता नहीं है। आज हम आपको इस वीडियो में भगवान शनिदेव का एक ऐसा मंत्र बताने जा रहे हैं जिसका सच्चे मन से जाप या श्रवण करने मात्र से ही आपकी एक जन्म की तो क्या, जन्मों जन्म की गरीबी खत्म हो जाएगी। जितना पैसा आएगा आपके जीवन में कि आप गिनते गिनते थक जाएंगे। आपको पैसा गिनने के लिए भी नौकर रखना पड़ेगा, क्योंकि भक्तों, जिस भक्त के ऊपर शनिदेव की कृपा हो जाती है उसकी किस्मत चमक जाती है। परंतु भक्तों, ये सब तभी संभव है जब आप सच्चे मन से इस मंत्र का जाप कम से कम 108 बार जाप जरूर करें। हाँ, घबराने की बिल्कुल भी आवश्यकता नहीं है। यदि आप किसी कारणवश इस मंत्र का जाप नहीं कर पाते हैं तो आप अपने मोबाइल फोन में चलाकर इस मंत्र को कम से कम 108 बार जरूर सुनें। यदि आप ऐसा कर लेते हैं तो आपका दिन दूना और रात चौगुना होने लगेगा। इतना पैसा आएगा आपके जीवन में जितना आपने कभी सोचा नहीं था। तो प्यारे भक्तों, आपको घबराने की बिल्कुल भी आवश्यकता नहीं है। आज शनिदेव महाराज के इस मंत्र को हो सके तो सच्चे मन से 108 बार इस मंत्र का जाप जरूर करें। तो चलिए भक्तों, बिना देरी किए हुए इस मंत्र का जाप शुरू करते हैं। परंतु भक्तों, आपको बता दें कि इस मंत्र को बीच में अधूरा बिल्कुल नहीं छोड़ना है, अन्यथा आपको लाभ नहीं मिल पाएगा। लेकिन हमें पूरा आशा और विश्वास है कि आप ऐसी गलती बिल्कुल भी नहीं करेंगे। तो चलिए इस मंत्र का जाप शुरू करते हैं। ओम श्री शनिश्चराय नमः। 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 ओम